निराशीर्यत चित्तात्मा। निराशीर्यत चित्तात्मा। त्यक्त सर्वपरिग्रहः। त्यक्त सर्वपरिग्रहः। शारीरं केवलं कर्म। शारीरं केवलं कर्म। कुर्वन्नाप्नोति किल्बिषम्। कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टो। यदृच्छालाभसन्तुष्टो। द्वन्द्वातीतो विमत्सरः। द्वन्द्वातीतो विमत्सरः। समः सिद्धावसिद्धौ च। समः सिद्धावसिद्धौ च। कृत्वापि न निबध्यते। कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य। गतसङ्गस्य मुक्तस्य। ज्ञानावस्थितचेतसः। ज्ञानावस्थितचेतसः। यज्ञायाचरतः कर्म। यज्ञायाचरतः कर्म। समग्रं प्रविलीयते। समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्महविः। ब्रह्मार्पणं ब्रह्महविः। ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्मैव तेन गन्तव्यम्। ब्रह्मैव तेन गन्तव्यम्। ब्रह्मकर्म समाधिना। ब्रह्मकर्म समाधिना। दैवमेवापरे यज्ञम्। दैवमेवापरे यज्ञम्। योगिनः पर्युपासते। योगिनः पर्युपासते। ब्रह्माग्नावपरे यज्ञम्। ब्रह्माग्नावपरे यज्ञम्। यज्ञेनैवोपजुह्वति। यज्ञेनैवोपजुह्वति। श्रोत्रादीनीन्द्रियाण्यन्ये। श्रोत्रादीनीन्द्रियाण्यन्ये। संयमाग्निषु जुह्वति। संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्य। शब्दादीन् विषयानन्य। इन्द्रियाग्निषु जुह्वति। इन्द्रियाग्निषु जुह्वति। सर्वाणीन्द्रियकर्माणि। सर्वाणीन्द्रियकर्माणि। प्राणकर्माणि चापरे। प्राणकर्माणि चापरे। आत्मसंयमयोगाग्नौ। आत्मसंयमयोगाग्नौ। जुह्वति ज्ञानदीपिते। जुह्वति ज्ञानदीपिते। द्रव्ययज्ञास्तपो यज्ञा। द्रव्ययज्ञास्तपो यज्ञा। योगयज्ञास्तथा परे। योगयज्ञास्तथा परे। स्वाध्यायज्ञानयज्ञाश्च। स्वाध्यायज्ञानयज्ञाश्च। यतयः संशितव्रताः। यतयः संशितव्रताः। अपाने जुह्वति प्राणम्। अपाने जुह्वति प्राणम्। प्राणे पानं तथा परे। प्राणे पानं तथा परे। प्राणापानगतिरुद्ध्वा। प्राणापानगतिरुद्ध्वा। प्राणायामपरायणाः। प्राणायामपरायणाः। अपरे नियताहाराः। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो। सर्वेऽप्येते यज्ञविदो। यज्ञक्षपितकल्मषाः। यज्ञक्षपितकल्मषाः। यज्ञशिष्टामृतभुजो। यज्ञशिष्टामृतभुजो। यान्ति ब्रह्म सनातनम्। यान्ति ब्रह्म सनातनम्। नायं लोकोऽस्त्ययज्ञस्य। नायं लोकोऽस्त्ययज्ञस्य। कुतोऽन्यः कुरु सत्तमा। कुतोऽन्यः कुरु सत्तमा। एवं बहुविधा यज्ञा। एवं बहुविधा यज्ञा। वितता ब्रह्मणो मुखे। वितता ब्रह्मणो मुखे। कर्मजान् विद्धितान् सर्वान्। कर्मजान् विद्धितान् सर्वान्। एव। एवं ज्ञात्वा विमोक्षसे। एवं ज्ञात्वा विमोक्षसे। श्रेयान् द्रव्यमयाद् यज्ञात्। श्रेयान् द्रव्यमयाद् यज्ञात्। ज्ञानयज्ञः परन्तप। ज्ञानयज्ञः परन्तप। सर्वं कर्माखिलं पार्थ। सर्वं कर्माखिलं पार्थ। ज्ञाने परिसमाप्यते। ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन। तद्विद्धि प्रणिपातेन। परिप्रश्नेन सेवया। परिप्रश्नेन सेवया। उपदेक्षन्ति ते ज्ञानम्। उपदेक्षन्ति ते ज्ञानम्। ज्ञानिनस्तत्त्वदर्शिनः। ज्ञानिनस्तत्त्वदर्शिनः। यज्ञात्वा न पुनर्मोहम्। यज्ञात्वा न पुनर्मोहम्। एवं यास्यसि पाण्डव। एवं यास्यसि पाण्डव। येन भूतान्यशेषेण। येन भूतान्यशेषेण। द्रक्ष्यस्यात्मन्यथो मयि। द्रक्ष्यस्यात्मन्यथो मयि। अपि चेदसि पापेभ्यः। अपि चेदसि पापेभ्यः। सर्वेभ्यः पापकृत्तमः। सर्वेभ्यः पापकृत्तमः। सर्वं ज्ञानप्लवेनैव। सर्वं ज्ञानप्लवेनैव। वृजिनं सन्तरिष्यसि। वृजिनं सन्तरिष्यसि। यथैधांसि समिद्धोऽग्निः। यथैधांसि समिद्धोऽग्निः। भस्मसात् कुरुतेऽर्जुन। भस्मसात् कुरुतेऽर्जुन। ज्ञानाग्निः सर्वकर्माणि। ज्ञानाग्निः सर्वकर्माणि। भस्मसात् कुरुते तथा। भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशम्। न हि ज्ञानेन सदृशम्। पवित्रमिह विद्यते। पवित्रमिह विद्यते। तत्स्वयं योगसंसिद्धः। तत्स्वयं योगसंसिद्धः। कालेनात्मनि विन्दति। कालेनात्मनि विन्दति। श्रद्धावान् लभते ज्ञानम्। श्रद्धावान् लभते ज्ञानम्। तत्परः संयतेन्द्रियः। तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्तिम्। ज्ञानं लब्ध्वा परां शान्तिम्। अचिरेणाधिगच्छति। अचिरेणाधिगच्छति। अज्ञश्च श्रद्धाधानश्च। अज्ञश्च श्रद्धाधानश्च। संशयात्मा विनश्यति। संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो। नायं लोकोऽस्ति न परो। न सुखं संशयात्मनः। न सुखं संशयात्मनः। योगसन्न्यस्तकर्माणम्। योगसन्न्यस्तकर्माणम्। ज्ञानसञ्छिन्नसंशयम्। ज्ञानसञ्छिन्नसंशयम्। आत्मवन्तं न कर्माणि। आत्मवन्तं न कर्माणि। निबध्नन्ति धनञ्जय। निबध्नन्ति धनञ्जय। तस्मादज्ञानसम्भूतम्। तस्मादज्ञानसम्भूतम्। हृत्स्थं ज्ञानासिनात्मनः। हृत्स्थं ज्ञानासिनात्मनः। छित्त्वैनं संशयं योगम्। छित्त्वैनं संशयं योगम्। आतिष्ठोत्तिष्ठ भारत। आतिष्ठोत्तिष्ठ भारत। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुन संवादे। श्रीकृष्णार्जुन संवादे। ज्ञानकर्म संन्यासयोगो नाम। ज्ञानकर्म संन्यासयोगो नाम। चतुर्थोऽध्यायः। चतुर्थ।